ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇಲ್ಲಿಯವರೆಗೆ ನಾವು ಶಿವದೇವರ ತುಂಬಾ ಮಂತ್ರವನ್ನು ಈ ಚಾನೆಲ್ ಅಲ್ಲಿ ಕೇಳಿದ್ದೇವೆ. ಆದ್ರೆ ಈ ಸೋಮವಾರ ನಾವು ತುಂಬಾ ಶಕ್ತಿಶಾಲಿ ಮತ್ತು ತುಂಬಾ ಅಪರೂಪವಾದ ವೇದಸಾರ ಶಿವಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಯಾವ ಭಕ್ತರು ಶಿವದೇವರ ಮೇಲೆ ಪ್ರೀತಿ ಮತ್ತು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳ್ತಾರೋ ಅವರ ಜೀವನದ ಚಿಂತೆಗಳೆಲ್ಲ ದೂರವಾಗ್ತದೆ, ನವಗ್ರಹ ದೋಷಗಳು ಪರಿಹಾರವಾಗ್ತವೆ, ಘೋರ ದುಷ್ಟಶಕ್ತಿ ಬಾಧೆ ಕೂಡ ದೂರವಾಗ್ತದೆ. ಕಷ್ಟ ಬೆನ್ನು ಬಿಡ್ತಿಲ್ಲದಿದ್ರೆ ಈ ಮಂತ್ರವನ್ನು 48 ದಿನಗಳ ಕಾಲ ಕೇಳಿ ನೋಡಿ, ಆಮೇಲೆ ಏನು ಬದಲಾವಣೆ ಆಯ್ತು ಅಂತ ನೀವೇ ಹೇಳ್ತೀರಿ. ಮಂತ್ರವನ್ನು ಸುಮ್ಮನೆ ಕೇಳುವುದಲ್ಲ, ದೇವರ ಎದುರು ಸ್ವಚ್ಛ ಬಟ್ಟೆಯ ಮೇಲೆ ಕೂತ್ಕೊಂಡು ಶಿವಪಾರ್ವತಿಯರನ್ನು ನೆನಪಿಸಿಕೊಂಡು ಕೇಳಬೇಕು. ಇಷ್ಟೇ ಅಲ್ಲದೆ ಈ ಮಂತ್ರ ಕಾಳಸರ್ಪ ದೋಷವನ್ನು ಕೂಡ ಪರಿಹರಿಸ್ತದೆ ಮತ್ತು ಮನಸ್ಸಿನಲ್ಲಿ ಸಂತೋಷ ಹಾಗೂ ತೃಪ್ತಿಯ ಭಾವವನ್ನು ಕೂಡ ತುಂಬುತ್ತದೆ. ಹೇಗೆ ಅಂತ ನೀವು ಕೇಳುವುದಾದ್ರೆ, ಶಿವದೇವರು ವೈರಾಗಿ ಮತ್ತು ಮಹಾನ್ ಯೋಗಿ. ವೈರಾಗಿಯರು ಮಾನಸಿಕ ಸಂತೋಷ ಮತ್ತು ತೃಪ್ತಿಯನ್ನು ಹೊಂದಿರ್ತಾರೆ ಮತ್ತು ಶಿವದೇವರು ತಮ್ಮ ಭಕ್ತರಲ್ಲಿ ಕೂಡ ಈ ಗುಣಗಳನ್ನು ತುಂಬುತ್ತಾರೆ. ಜೊತೆಗೆ ಈ ಮಂತ್ರ ಸಕಲ ಭಯವನ್ನು ದೂರ ಮಾಡ್ತದೆ ಮತ್ತು ಆಪತ್ತುಗಳಿಂದ ಸದಾ ರಕ್ಷಣೆ ಕೊಡ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಇದೊಂದು ವಿಷಯವನ್ನು ನಿಮ್ಗೆ ತಿಳಿಸ್ತೇನೆ ನೋಡಿ. ಶಿವದೇವರ ವಾಹನ ನಂದಿದೇವ್ರು. ನಂದಿ ಅಂದ್ರೆ ಬಸವ. ಬಸವ ಬರೀ ಸಸ್ಯಾಹಾರವನ್ನು ಸೇವಿಸುವುದು. ಆದ್ರೆ ಪಾರ್ವತಿ ತಾಯಿಯ ವಾಹನ ಸಿಂಹದೇವರು. ಸಿಂಹದೇವರು ಬರೀ ಮಾಂಸಾಹಾರವನ್ನೇ ಸೇವಿಸುವುದು. ಆದರೆ ಇಲ್ಲಿ ಆಶ್ಚರ್ಯದ ವಿಷಯ ಏನಂದ್ರೆ, ನಂದಿ ಮತ್ತು ಸಿಂಹ ಇವರಿಬ್ಬರು ಕೂಡ ಕೈಲಾಸದಲ್ಲಿ ಗೆಳೆತನದಿಂದ ಬಾಳ್ತಾರೆ. ಇದರ ಒಳ ಅರ್ಥ ಏನಂದ್ರೆ, ಯಾರ ಮೇಲೆ ಶಿವಪಾರ್ವತಿಯರ ಆಶೀರ್ವಾದವಿರ್ತದೋ ಅಲ್ಲಿ ಅಸಾಧ್ಯವೂ ಕೂಡ ಸಾಧ್ಯವಾಗ್ತದೆ ಮತ್ತು ದ್ವೇಷಿಸುವವರು ಕೂಡ ಪ್ರೀತಿಯಿಂದ ಬಾಳ್ತಾರೆ ಅಂತ. ಹಾಗಾಗಿ ನಾವೆಲ್ಲರೂ ಶಿವದೇವರ ಆರಾಧನೆಯನ್ನು ಮಾಡ್ತಾ ಶಿವದೇವರ ಕೃಪೆಯಿಂದ ಈ ಗುಣಗಳನ್ನು ಪಡ್ಕೊಳ್ವ. ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿದ ನಂತರ ನೀವು ಈ ಮಂತ್ರವನ್ನು ಮುಂಚೆ ಕೇಳಿದ್ದೀರಾ ಇಲ್ವಾ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ತಿಳಿಸಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಶ್ರೀ ರಾಧಾ ತಾಯಿ ಯಾವ ನದಿಯಲ್ಲಿ ಉದ್ಭವಿಸಿದ್ರು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ, ಯಮುನಾ ನದಿಯಲ್ಲಿ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಸುರೇಶ್ ಜಾಧವ್. ಸುರೇಶ್ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಶಿವದೇವರು ಶಿವಲಿಂಗದಲ್ಲಿ ಎಷ್ಟು ದೇವರಿಗೆ ಸ್ಥಾನವನ್ನು ಕೊಟ್ಟಿದ್ದಾರೆ? A 1, B 3, C 4, D 5. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ವೇದಸಾರ ಶಿವಮಂತ್ರವನ್ನು 108 ಸರ್ತಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ನಮೋ ಶಿವಪಾರ್ವತಿ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ, ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಪ್ರೆಸ್ ಮಾಡಿ. ಆನ್ಲೈನಿಂದ ಕುಂಕುಮ ಖರೀದಿಸುವವರು ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಕುಂಕುಮವನ್ನು ಖರೀದಿಸಬಹುದು. ಅಜಂ ಶಾಶ್ವತಂ ಕಾರಣಂ ಕಾರಣಾನಾಂ ಶಿವಂ ಕೇವಲಂ ಭಾಸಕಂ ಭಾಸಕಾನಾಂ ತುರೀಯಂ ತಮಃ ಪಾರಮಾದ್ಯಂತಹೀನಂ ಪ್ರಪದ್ಯೆ ಪರಂ ಪಾವನಂ ದ್ವೈತಹೀನಂ. ಅಜಂ ಶಾಶ್ವತಂ ಕಾರಣಂ ಕಾರಣಾನಾಂ ಶಿವಂ ಕೇವಲಂ ಭಾಸಕಂ ಭಾಸಕಾನಾಂ ತುರೀಯಂ ತಮಃ ಪಾರಮಾದ್ಯಂತಹೀನಂ ಪ್ರಪದ್ಯೆ ಪರಂ ಪಾವನಂ ದ್ವೈತಹೀನಂ. ಅಜಂ ಶಾಶ್ವತಂ ಕಾರಣಂ ಕಾರಣಾನಾಂ ಶಿವಂ ಕೇವಲಂ ಭಾಸಕಂ ಭಾಸಕಾನಾಂ ತುರೀಯಂ ತಮಃ ಪಾರಮಾದ್ಯಂತಹೀನಂ ಪ್ರಪದ್ಯೆ ಪರಂ ಪಾವನಂ ದ್ವೈತಹೀನಂ. ಅಜಂ ಶಾಶ್ವತಂ ಕಾರಣಂ ಕಾರಣಾನಾಂ ಶಿವಂ ಕೇವಲಂ ಭಾಸಕಂ ಭಾಸಕಾನಾಂ ತುರೀಯಂ ತಮಃ ಪಾರಮಾದ್ಯಂತಹೀನಂ ಪ್ರಪದ್ಯೆ ಪರಂ ಪಾವನಂ ದ್ವೈತಹೀನಂ. अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्। अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां। तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं द्वैतहीनम्।